रुन्धे रुन्धिनि नमः झम्बे झम्बिनि नमः मोहे मोहिनि नमः स्तम्भे स्तम्भिनि नमः सर्वदुष्टप्रदुष्टानां सर्वेषां सर्ववाक्सिद्धचक्षुर्मुखगदिजिह्वा स्तम्भनं कुरु कुरु शीघ्रं वश्यम् ऐं ह्लौं टः डः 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 हुम् अस्त्राय पठ ॐ ऐं ह्रीं श्रीं ऐं ग्लौं ऐं नमो भगवति वाक्कालि वाक्कालि वाराहि वाराहि वराहमुखि वराहमुखि अन्धे अन्धिनि नमः रुन्धे रुन्धिनि नमः झम्बे झम्बिनि नमः मोहे मोहिनि नमः स्तम्भे स्तम्भिनि नमः सर्वदुष्टप्रदुष्टानां